श्रीविष्णुकवचं पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वम् आनन्दकृद्भातु अतस्तात्सार्ङ्गभृत्सता पादौ पातु सरोजाङ्घ्रिः जङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्दः गुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु मृगेसरी करौ मे कालियारादिः भुजो भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्दौ मेकं समर्दनः नारायणो व्यान्नासां मे कर्णौ केशिप्रभञ्जनः कपोले पातु वैकुण्ठः जिह्वां पातु दयानिधिः हास्यं दशास्य हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवौ मे पातु भूमेशोः ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मां शेषसायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निजलेभ्यो माम् आपद्भ्यो पातु वामनः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः। इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम्।